and correct. Okay, let's start. ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदौ अश्रुपूर्णाकुलेक्षणं क्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्य हत्वार्थ हत्वार्थ अत्वार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः नहि यान् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य इन्द्रियाणाम् इन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राजं रुद्राणामपि चाधिपत्यम् अपि चा not अपि छ अपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा अशोचान् अशोच्यानन्वशोचस्वं प्रज्ञावादौश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देह आगमा आगमापायिनो नित्याः तांस्तु तिक्षस्व भारत यौ हि न व्यथयन्त्येते पुरुषं पुरुषश्लभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते अविनाशितु अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवत्ते देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत तस्माद्युध्यस्व तस्माद्युध्यस्व भारत ययेनौ वेत्ति हन्तारं यश्चैनन्मन्यते वेदा विनाशिनम् वेदाविनाशिनं नित्यं य एनमजमव्ययं कथौ स पुरुषः पार्थ correct yes यति हन्तिकं वासौचिजीर्णानि यथा again vasansi again विहाय यथा again sorry वासौंसि जीर्णानि vasamsi sa वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयान्ति नवानि देहे nainam नैन्दन्ति शस्त्राणि शस्त्राणीण say नैनन्दन्ति that again start from the nainam दन्ति शस्त्राणि नैनन्दति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष एव च नित्यः सर्वगतस्थाणुः अचलोऽयौ सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि हरि ओम श्री गुरुभ्यो नमः हरि ओम श्री कृष्णार्पणमस्तु excellent well done well prepared just monitor the so what you do you sit with the open book and wherever is the you look into that verse and then close your eyes and say only that practice is needed memory wise
composure, face expression, everything is excellent. Okay. Loads of love to you. All the best. May Krishna's blessing always shower on you. Well Thank done. you. Well, Hari Om. When Bhashini is chanting, you can also join if you want to practice because she is also from 1 to 25. So if you want to get some other, because I may not ask her the same things what I have asked you. So if you want to practice, you can be. But if you think it's enough, you want to leave, that was also fine. Okay. So first we'll do with Bhashini, Pramyaji, then we'll do so that Arjun gets free faster. He need not leave. Okay. Okay. Bhashini, let's start from Kutastva. कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते रुद्रं हृदय दौर्बल्यं त्यक्तोत्थिष्ठ परन्तप त्यक्तोत्तिष्ठति अल्पप्राण. त्यक्तोत्तिष्ठ परन्तप Th is a Mahaprana. त्यक्तोत्तिष्ठ परन्तप Chaita अर्जुन न चैतद्विद्मः कतरन्नो गरीयः यद्वा जेमयदिवानो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः एवमुक्त्वा एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दं मुक्त्वा तूष्णीं बभूवः then न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः बभूवः ब अल्पप्राण. बभूवः तमुवाच ऋषिकेश त्वेवाहम् न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यं हि न व्यतयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा अच्छेद्योऽयं मदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयम् अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि Hari Om, you have to say and stuff. हरि Yeah. Good. Well done. Well done. Little Mahapranas are missing here and there. Otherwise, memory-wise, you have done very good. Loads of love to you. Loads of best wishes. May Krishna be with you. All the best, darling. Hari Om Bhashini. Hari Om Arjun. All the best to both of you. Come out shining tomorrow. If any doubt is there, don't hesitate to text me something. And if you want to practice again, if I have that time, then tomorrow again we can do if you want to. But I'm not sure about because if some classes or something is happening, then I'll start. But if you feel that you're not confident and want to spend some time with me, message. Otherwise, you all are well prepared. Hari Om. Hari Om. Hari Om. Hari Om. Hari Om. Yes, we'll start with you. Start from beginning.
ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यम् आस्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्दप। अर्जुन कार्पण्य। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्दप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। मात्रा स्पर्शास्तु। हि न व्यथयन् न व्ययन्ते ते Again, पुरुष again, again. यौ हि न can you close the kitchen door? यौ हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नास अंतवंत। अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। ययेन तथा शरीराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। न नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः। जातस्य हि ध्रुवो। Sorry, my connection had dipped down. Sorry. Let's. जातस्य हि ध्रुवो। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना। स्वधर्मम्। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। हतो अथ वा। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। ततो युद्धाय युज्यस्व। Uh, No, तस्मादुत्तिष्ठ again, again. Start from हतो वा.
हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसि महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः समदुःखे सुखदुःखमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि Naivam, not naivam, naivam. Okay, sorry. नैवं पापमवाप्स्यसि एषा ते भीता साङ्ख्ये. Vyavasayatmika. There are two. Which one? You start, then we'll see. व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन. Another one. व्यवसायात्मिका बुद्धिः समाधौ न विधीयते Yamimam. यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः Traigunya. कामात्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः नि- निर्योगक्षेम आत्मवान् ओम श्री हरि ओम श्री गुरुभ्यो. Good, good. Just see the last few. Otherwise, you have done very well. Just little bit more revision between 35 to 45. There, that's all. You've done. No, no problem. All the best to you. May Krishna be with you. You will come out shining colors. All the best. You didn't ask much of the second, third pada and all. It That's won't okay. be asked. It won't be asked. Okay. So we did just like what is going to be asked over there. Second, third pada, they won't ask. Because we were trying really hard. So no, so that was like for the preparation. Preparation has to be Correct. best. But Yeah. for the competition, we'll have to just do this much only. So well done. Okay. Thank you. Thank you. Hari Om Varshaji. Hari Om. All the best to you. Hari Om. Hari Om, sweetu. All ready. Hari Om. Hari Om, darling. Looking very cute and sweet and fresh. Thank Okay. My pleasure. So let us start for you from Yes. beginning in the way you are going to say in front of judges. Spine straight, shoulders relaxed, join hands, and loud voice. ॐ श्री परमात्मने नमः अथ द्वितीयोऽध्यायः अथ द्वितीयोऽध्यायः ध्यायः न ध्यायः ध्यायः अथ द्वितीयोऽध्यायः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्दप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन यशोभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपि हलोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वाणोजयेयुः यानेव हत्वा न जिजीविषामः देव स्थिताः प्रमुखे धार्तराष्ट्राः Say again. Devasthita. देव स्थिताः प्रमुखे धार्तराष्ट्राः
कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वं धर्मसम्मूढचेताः यच्छ्रेयस्यानुष्ठितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नं न हि प्रपश्यामि नहि प्रपश्यामि न हि हि न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नं वृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्दप न योत्स्यैति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् Sweetu, this is fantastic. This is all you have to go and do over there. They won't ask you anything in between. They'll make you chant all the 10 verses. Okay, darling? So now today where we have corrected Athadvitiyodhyayaha. Say that line again. अथ द्वितीयोऽध्यायः Devasthitav pramukhe kha. Say that line. देवस्थिताः प्रमुखे धार्तराष्ट्राः Excellent. Well done. So you will do very well today. I'm very confident. May Krishna be with you. May his blessings be on you always. Loads of love to Thank you. you. And all the best to you, darling. Love you so very much. Hari Om, darling. Hari Om. Hari Om. All the best.